දෙවියන් වැඩමවා යකුන් යක්ෂණියන් බැඳ වැඩගත් මාතර අපරැක්ක වෛද්‍ය රංකොත් ගුරු පරපුරේ නොවරදින බල සම්පන්න අභිරහස් ගුරුකම්. ගුප්ත විද්‍යා විශාරද, ගුප්ත විද්‍යා ගවේෂණ සම්මානලාභී විහාරාධිපති පූජ්‍ය ජුබ්බිලියේ ධම්මසිරි ගුරු හාමුදුරුවෝ ඕනෑම ගුරුකම් කටයුත්තක් සඳහා විශ්වාසයෙන් නමතන්න. ඉමෝ වයිබර් WhatsApp සඳහා 071 89 83 254. දේව කතා තත්පර 30කින් ක්‍රියාත්මක වෙන කාම දෙවියන්ගේ අතිශය බලගතු රූපවශී මන්ත්‍රය තමයි අද දේව කතා YouTube නාලිකාවෙන් ඔයාලට ගෙනාවේ. ඔයාගේ හිතේ ඉන්න ඕනම කෙනෙක් අසුරු සැනකින් ඔයා වෙතට ආකර්ෂණය කරවන්න පුළුවන් බලයක් තියෙන මේ මන්ත්‍රය ඔයා අහනකොට එයාගේ රූපය ගැන විතරක්ම හිතන්න ඕනේ. ඒ කියන්නේ ඔයාගේ හිතේ ඉන්න කෙනාගේ බාහිර පෙනුම, ඇවිදින විදිහ, hina වෙන විදිහ වගේ දේවල් හිතින් හිතාගෙන තමයි ඔයා මේ මන්ත්‍රය අහන්න ඕනේ. ඒ වගේම කොයිම වෙලාවකවත් වෙන වෙන දේවල් වලට අවධානය යොමු කරන්න එපා මේ මන්ත්‍රය අහනකොට. ඔයා මේ විදිහට මේ මන්ත්‍රය අහනකොට ඔයා එයාගේ රූපයට ආකර්ෂණය වෙලා තියෙන විදිහටම එයත් ඔයාගේ රූපයට ආකර්ෂණය වෙන්න ගන්නවා හරියට කාන්දමක් වගේ. ඉතින් ඔයා කලින් කිව්ව විදිහටම මේ මන්ත්‍රය අහනවා නම් අහලා ඉවර වෙන්නත් කලින් මොනම ක්‍රමයකින් හරි ඔයාට පොඩි ඉඟියක් ලැබෙනවා. ඒ වගේම ඔයාට මේ මොහොතේම යම්කිසි ඉඟියක් ලැබුණත් උපරිම ප්‍රතිඵල ලබා ගැනීමට අනිවාර්යයෙන්ම දින 21ක් සම්පූර්ණ වෙනතුරු සෑම දිනකම පහසු වේලාවක මන්ත්‍රයට සවන් දෙන්න. එතකොට තමයි ඔයාට ස්ථීර ප්‍රතිඵල ලැබෙන්න පටන් ගන්නෙ. ඉතින් ඔයාගේ හිතේ තියෙන කාරණාව ඒ විදිහටම ඉටු වෙන්න කාම දෙවියන්ගේ ආශිර්වාදය ලැබෙන්න කියලා අපි හදවතින්ම ප්‍රාර්ථනා කරනවා. ඉතින් මේ මන්ත්‍රය ශ්‍රවණය කරන්න කලින් දේවකතා YouTube නාලිකාව තාමත් ඔයා subscribe කරලා නැත්නම් අපිව subscribe කරලම හිතේ විශ්වාසයෙන් මෙතෙන් සිට මන්ත්‍රයට සවන් දීම ආරම්භ කරන්න. ह्रीं कामदेवाय सम्मोहन प्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा. ह्रीं कामदेवाय सम्मोहन प्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा. ह्रीं कामदेवाय सम्मोहन प्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा. ह्रीं कामदेवाय सम्मोहन प्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा. ह्रीं कामदेवाय सम्मोहन प्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा. ह्रीं कामदेवाय सम्मोहन प्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा. ह्रीं कामदेवाय सम्मोहन प्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा. ह्रीं कामदेवाय सम्मोहन प्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा.
ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षणभरं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षणभरं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षणभरं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षणभरं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षणभरं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षणभरं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षणभरं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षणभरं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षणभरं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षणभरं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षणभरं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षणभरं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षणभरं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षणभरं लिखेत् द्रां द्रीं क्लीं स्वाहा।
ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा।
ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा।
ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पबाणस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा।
ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा। ह्रीं कामदेवाय सम्मोहनप्रियाय वश्येत् कामं करोति पुष्पभानस्य अङ्गोपाङ्गं रूपकान्ति समृद्धिं वश्य भवेत् सर्वाकर्षण परं लिखेत् द्रां द्रीं क्लीं स्वाहा।